तन्नः समादिशोपायम् येन ते चरणाब्जयोः स्मृतिर्यथा न विरमेदपि संसरतामिह। भागवतस्य दशमस्कन्धे जरासन्धेन बद्धाः राजानः कृष्णं दृष्ट्वा एवं तं प्रार्थयामासुः। कृष्णस्य सन्दर्शनेन यः आह्लादः तेषां समजायत तेन परिहृतदुःखाः ते नृपाः प्राञ्जलयः ऋषिकेशं तम् अनेकाभिः गीर्भिः प्रशंसुः। प्रपन्नानां भक्तानां आर्तिपरिहारक अव्यय देवदेवेश घोरसंसारस्य पीडया निर्विण्णान् प्रपन्नान् अस्मान् त्वं पाहि। सर्वे वयमपि संसारे परिवर्तमानाः तातप्यमानाश्च स्मः। तथापि भवतः चरणाब्जयोः स्मृतिः न क्षीयेत, तथा कश्चन उपायोऽपि भवतैव उपदेष्टव्यः इति तेषां राज्ञां प्रार्थना। अस्मिन् संसारे मृगतृष्णां मरीचिकामेव जलाशयं मन्यमानाः बालाः मूर्खाः यथा पुनः पुनः पीड्यन्ते, एवं अनित्यमेतत् लौकिकं विभवं लौकिकीं सम्पदम् अनित्यामेव नित्यामिते भ्रमन्ति दुर्जनाः। यद्यपि अस्मिन् संसारे अनेकानि जन्मानि सर्वैः अस्माभिः राजभिः तथा सर्वैरपि जीवैः स्वीकृतान्येव। पशु पक्षि मीन कृमि कीटादिरूपेण नैकविधानि जन्मानि प्रायः सर्वेपि जीवाः अनुभवन्त्येव। यद्यपि तिर्यक् जन्तुषु भगवतः स्मृतिः सुदुर्लभा एव। मनुष्यजन्मनि तु भगवत्स्मृतिः साध्या भवेदपि, तथापि अस्मिन् संसारे वर्तमानानां जनानां मायायाः कारणेन प्राचीनः संस्कारः न स्मर्तुं शक्यते। तेन कारणेन मनुष्यजन्मनि यत् साध्यं भगवत् संस्मरणं तदपि अज्ञानां बालानां न सुलभं भवेत्। तत्र कश्चन महान् प्रयत्न एव विधीयेत। श्लोकोऽयं पूर्वोक्तदिशा यद्यपि भागवते जरासन्धबद्धैः राजभिः भगवत्प्रार्थनारूपत्वेन व्यधीयत, तथापि अयं श्लोकः तन्नः समादिशोपायं येन ते चरणाब्जयोः इति श्लोकः सर्वेषामपि संसारे परिवर्तमानानां जीवानां
जीवने अन्वयं प्राप्तुमर्हति। यद्यपि एते राजानस्तु जरासन्धेनैव बद्धाः, जरासन्धबन्धनं तु अल्पकालिकम्, अपि च तत् बन्धनं परिहर्तुं स्वयं कृष्ण एव तत्र आजगाम, मोचयामास च तान् नृपान्। सर्वेषाम् अस्माकं सांसारिकबन्धनं तु जरासन्धबन्धनापेक्षया दीर्घकालीनम्, अपि च सर्वेषाम् अस्माकं जीवने साक्षात् कृष्णः अत्र आगत्य नैवास्मान् मोचयिष्यति। परोक्षरूपेण अनुगृह्णीयात्, परन्तु अपरोक्षरूपेण नैव अस्मत्सदृशान् जीवान् सः मोचयिष्यति। जरासन्धबन्धनस्य सांसारिकबन्धनस्य किञ्चित् साम्यमपि एवम् अनुभूयते। अस्मिन् संसारे जन्मबन्धः, जराबन्धः अर्थात् वार्धक्यबन्धः, अपि च मृत्युबन्धः इति त्रयः बन्धाः अनुभूयन्ते। जरासन्धबन्धे तु एक एव बन्धनप्रकारः। जरासन्धबन्धने तु बन्धनस्य कारणं केवलं जरासन्धस्य इच्छा एव। अस्मिन् संसारबन्धे तु भगवतः ईश्वरस्यैव इच्छा मूलकारणम् इति शास्त्रेषु संवर्ण्यते। अशरीरस्य जीवस्य शरीरोत्पत्तिकारणम् ईश्वरेच्छा प्राथमिकी, विना तां नहि किञ्चन द्वितीया प्रकृतिः प्रोक्ता इति भागवते तात्पर्ये यथा वर्ण्यते। मूलतः अशरीरोऽयं जीवः, तथाप्ययं जीवः ईश्वरेच्छया अपि च ईश्वरेच्छाधीन मायया च प्रकृति नाम्न्या बन्धनं प्राप्नोति। बद्धश्च नैकविधानि शरीराणि प्राप्नोति। तेषु नैकविधेषु शरीरेषु अनेकविधानि दुःखानि अनुभवन्नसौ महान्तं नैराश्यविशेषं प्राप्नोति, निराशः भवति जीवने। तेन च नैराश्येन को लाभः महता धर्मेण आचरितेन, को वा लाभः भगवतः चरणाब्जाभ्यां पूजिताभ्याम् इति भगवदर्चनविषये विमुखोऽपि भवेदेव नूनं, यथा सर्वैः अस्माभिः अनुभूयते। आधिव्याधिनिमित्तेन सर्वेषाम् अस्माकं विक्षिप्तमनसां भगवतः गुणानां स्मरणे शक्तिरेव नैव अवशिष्यते। तस्मिन् प्रसंगे भगवानेव सर्वेश्वरः, तस्य स्मृतिः यथा भवेत्, अस्माकं शक्तिः यथा भवेत्, तथा स एव कञ्चन उपायं समादिशेत्। नान्यः पन्था विद्यते अयनाय, बन्धको भवपाशेन भवपाशाच्च मोचकः, कैवल्यतः परं ब्रह्म विष्णुरेव न संशयः। भगवानेव सर्वानस्मान् संसारपाशेन अभान्सीत्, स एव च सर्वानस्मान् मोचयिष्यति। मोक्षे च महान्तम् आनन्दमपि स एव
अनुभावयते। अतः यथा राजभिः जरासन्धबद्धैः भगवान् कृष्णः प्रार्थ्यत, तथा सर्वैरस्माभिः संसारबद्धैः जीवैरपि भगवानेव सर्वेश्वरः कृष्णः प्रार्थ्येत। यथा अयं कश्चन प्रसिद्धः श्लोकः, कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः इति। प्रणतानां जनानां जरासन्धबद्धानां राज्ञां वा संसारबद्धानां सर्वेषां जीवानां वा क्लेशनाशनः अयमेव गोविन्दः। तस्मै कृष्णाय वासुदेवाय हरये परमात्मने नमो नमः इति।